जानीयुः एव भवन्तः यद् 19 विश्वसंस्कृतसम्मेलनस्य आयोजनं नेपालदेशस्य राजधान्यां भव्यतया आयोजितम् अभवत्। अत्र अवसरे 28 संख्याकानि विविधविषयकाणि सत्राणि आयोजितं जातानि। तेषु एव सत्रेषु अन्यतमं सत्रं कुलपतीनां मेलनपरम् असिद्ध्यत्, यत्र भारतस्य 15 संस्कृतविश्वविद्यालयानां कुलपतयः केचन च विशिष्टाः विद्वांसः उपस्थिताः आसन्। एतस्मिन् सत्रे कुलपतयः तत्तुल्याः च विद्वांसः संस्कृतक्षेत्रगतसमस्याः तन्निराकरणोपायान् च विशिष्य चर्चितवन्तः। कुलपतीनां मेलनक्रमे केचन विचारविशेषाः समक्षमायाताः। तावद् विश्वसंस्कृतसम्मेलनस्य वैशिष्ट्यविषये कुलपतिभिः स्वविचाराः प्रकटिताः। हिमालय राज्यस्य क्रोडे अयं कार्यक्रमः सम्पन्नता मगात्। वस्तुतः अस्तुत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। नगाधिराजस्य सान्निध्ये यत्किमपि भवति तस्य अधिराजत्वं स्वयमेव जायते। अतः समग्रमिदं सम्मेलनं दिव्यं जातम् इति वक्तुं शक्यते। अतः अस्मिन् सम्मेलने एकः कश्चन नवः उपक्रमः स्थापितः। तत्र महिलाविदुष्यः याः सन्ति तासामपि शास्त्रार्थे मतिः गतिश्चाप्यस्ति। अतः तां गतिं समीक्ष्य अत्र महिला विदुषीणां सम्मेलनं तेषां वाक्यार्थविषये शास्त्रार्थः अभूत्। अयं कश्चन नूतनः प्रयासः, नूतनम् अनुष्ठानमासीत्। तदपि साफल्यमगात् इत्यपि सन्तोषविषयः। कुलपतीनां मेलनसत्रात् परं विचारमन्थनस्वरूपं वचो विशेषं श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकवर्यः विशिष्य विज्ञापितवान्। भारते या नूतना शिक्षानीतिः प्रवर्तिता वर्तते, राष्ट्रीय शिक्षानीतिः प्रवर्तिता वर्तते, तत्र संस्कृतस्य कृते भारतीयज्ञानस्य कृते महन् महत्त्वम् अधायि। अतः तस्य कथं क्रियान्वयनं क्रियताम् इति दिशा नैके कुलपतयः मिलित्वा विचारं कृतवन्तः। तस्य एकः पन्थाः निर्धारितोऽभूत्। तं पन्थानम् अनुसृत्य राष्ट्रीय शिक्षानीतिः संस्कृतसम्बलिता स्यात्। संस्कृतसम्बलिता सती स्वकीयम् उद्देश्यं लप्स्यते इत्यपि समेषाम् आकाङ्क्षा अस्ति, समेषां दृढः विश्वासः अस्ति। तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर GSR कृष्णमूर्तिवर्यः अपि विश्वसंस्कृतसम्मेलनं समालक्ष्य अथ संस्कृतगतं भविष्यं च अवलम्ब्य विचारजातं स्वकं सर्वसमक्षं पुरस्कृतवान्। नेपालदेशः अस्माकं देशश्च समानरूपा एव भवन्ति। एतेषां संस्कृतयः अत्यन्तं साम्यं भजन्ति। अतः इतः पूर्वमपि अस्माकं विश्वविद्यालयैः विशेषतः तिरुपति विद्यापीठसमये तस्मिन् समये इण्डो नेपाल् समावेशः, इण्डो नेपाल् कान्फरेन्स् इति विदेशराज्यालयात् मन्त्रालयात् MOU कृत्वा तादृशं कार्यक्रमं सञ्चालितवन्तः। इदं निश्चयं भवेत्, AI आगतं, AI पर संस्कृत पर AI एवं रूपेण पाठ्यांशाः निर्मेयाः भवन्ति। संस्कृतं पठ आधुनिको भव। इदं च पुनः अत्रापि भवेत्, आधुनिको भव संस्कृतं पठ इति। एवम् अस्माकम् आदर्शवाक्यं भवेत् चेत् सर्वे प्रयतामहे। यदि केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेडिवर्यः तावत् इतः पूर्वमेव विश्वसंस्कृतसम्मेलनानुषङ्गेण अन्ताराष्ट्रीय संस्कृताध्ययनसमवायस्य प्रथमाध्यक्षस्य V राघवन्वर्यस्य विशिष्टं वचनजातं स्मृतवान्। तत्स्मारं स्मारं च आधुनिकयुगे संस्कृतस्य प्रासङ्गिकतां किं वा अपेक्षिताम् अधिकाधिकोपयोगितां युद्धातङ्कवाद विरहि समाजं च अभिलक्ष्य अथ सर्वत्र शान्तिमयत्वं सम्प्रार्थ्य असौ निस्संशयं सर्वान् संस्कृतं प्रति अभिप्रेरितवान्। मैत्रीं भजत अखिलहृज्जेत्रीं, मैत्रीं भजत अखिलहृज्जेत्रीं
आत्मवदेव परानपि पश्यत, आत्मवदेव परानपि पश्यत, युद्धं त्यजत स्पर्धां त्यजत, युद्धं त्यजत स्पर्धां त्यजत, त्यजत परेषु अक्रममाक्रमणं, त्यजत परेषु अक्रममाक्रमणं। जननी पृथिवी कामदुघास्ते, जननी पृथिवी कामदुघास्ते, जनको देवः सकलदयालुः, जनको देवः सकलदयालुः। दाम्यत दत्त दयध्वं, दाम्यत दत्त दयध्वं जनताः श्रेयो भूयात् सकलजनानां, श्रेयो भूयात् सकलजनानां। संस्कृतं लोकभाषा शास्त्रभाषा च नूनं तावत् संस्कृतप्रसिद्धिं हि एतां तत्र नेपालदेशे सर्वे संस्कृतप्रियाः समीक्षितवन्तः। यतः विविधसत्राणाम् अनुष्ठानक्रमे शास्त्रभाषायाः संस्कृतस्य स्वरूपं सर्वसमक्षमानेतुं तत्र शास्त्रार्थसभायाः अपि समायोजनं जातं, यत्र संस्कृतशास्त्रधुरन्धराः आचार्याः प्रतिभान्विताः युवानः च विविधशास्त्रतत्त्वानाम् आक्षेपतत्परिहारादिकम् अवलम्ब्य शास्त्रनवनीतमेव साक्षात् पुरस्कृतवन्तः। तद्वत् एवं सावच्छिन्न नाम विभाजकतावच्छेदकवत् वान् धर्मः नाम अभावतादृशघटत्वरूपधर्मः छिन्न अभिषेकप्रतीतिविषयतावच्छेदकं यत् तदवच्छिन्नाभिषेकप्रतीतिविषयतावच्छेदकं तद्रूपावच्छिन्नविषयताशाली निश्चयत्वव्यापका प्रकृतानुमिति प्रतिबन्धकता तद्रूपावच्छिन्नत्वम् इति छेदकसम्बन्धयोः व्याप्यव्यापकभावे तेन सम्बन्धेन उद्देश्यतावच्छेदक धर्मयोरपि व्याप्यव्यापकभावः वैयाकरणानाम् अभिमत एव इति वैयाकरणैः अङ्गीकर्तव्यः। तत्र विश्वसंस्कृतसम्मेलने संस्कृतस्य अनेक विशिष्टपक्षाः प्रतिपदं दृष्टिं गताः। शास्त्रार्थ वाक्यार्थ कविगोष्ठी परिचर्चा सत्रादिभिः सह तत्र अष्टावधानस्वरूपं प्रदर्शयितुमपि विशिष्टं सत्रम् अनुष्ठितम् अभवत्। इह अपि युवभिः अष्टावधानस्वरूपानुगुणं स्वस्वप्रतिभा सर्वसमक्षम् उपस्थापिता। दिल्ली विश्वविद्यालये प्रोफेसर वरुण गुलाटी द्वारा विरचितस्य हिंदू थॉट इत्याख्यस्य पुस्तकस्य विमोचनं केन्द्रीयमन्त्री गजेन्द्र सिंह शेखावतः विहितवान्। अत्रावसरे असौ भारतीयसंस्कृतिमाधृत्य उक्तवान् यत् अस्माकं ऋषयः अस्मान् वेदैः सह संयोजितवन्तः इति।